नमस्ते भगिनी। ओम श्री परमात्मने नमः। अथ श्रीमद्भगवद्गीता षष्ठोऽध्यायः आत्मसंयमयोगः। श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः। यं सन्न्यासमिति प्राहुः योगं तं वित्ति पाण्डव न ह्यसन्न्यस्त्यसङ्कल्पः न ह्यसन्न्यस्तसङ्कल्पः योगो भवति first itself I got stuck up. न ह्यसन्न्यस्य संकल्पः योगो भवति दुःखः योगो भवति कश्चन योगो भवति कश्चन आरुरुक्षोर्मुनेर्योगम् कर्मकारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते। यदा हिनेन्द्रियार्थेषु न कर्मस्वनुषज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदुच्यते। उद्धरेनात्मनात्मानम् आत्मानमवसादयेत् ह्यात्मैव ह्यात्मनो बन्धुः आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः बन्धुरात्मा मनस्तस्य येनात्मैवात्मना जितः। अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत्। चितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टाश्मकाञ्चनः सुहृन्मित्रार्युदासीनमध्यस्तद्वेष्य बन्धुषु चाधुष्वपि च पापेषु समबुद्धिर्विशिष्यते। शुचौ योगी युञ्जीत सततम् स्थिरमासनमात्मनः आत्मानं रहसि स्थितः आत्मानं रहसि स्थितः एकाकीयत चित्तात्मा विगत निराशीर परिग्रहः युञ्जन्नेवं सदात्मानं स्थिरमासनमात्मनः। शुचौ देशे No, next this one I repeated. शुचौ देशे प्रस्थाप्य स्थिरमासनमात्मनः नात्युच्छ्रितन्नातिनीचं शैलाजिनकुशोत्तरम् तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्यात् योऽहमात्मविशुद्धये समङ्काय शिरो ग्रीवं धारयन्नचलन् स्थितः स्थिरः स्थितः धारयन्न स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन्।
प्रशान्तात्मा विगतभीः ब्रह्मचार्युव्रते स्थितः आत्मसंयम मनस्संयम्य संयम मनस्संयमच्चित्तः युक्त आसीत मत्परः युञ्जन्नेवं right भगिनी युञ्जन्नेवं सत्मनं योगी नियतमानसः शान्तिं निर्वाणपरमां मत्संस्थामधिगच्छति नात्यस्नतस्तु योगोऽस्ति न चैकान्त योगोऽस्ति न चैकान्तमनश्नतः न चातिस्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यत् यत्रो परमते चित्तम् यदा विनियतं यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यः युक्त इत्युच्यते तदा यथा दीपो निवातस्तः नेङ्गते सोपमा स्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन् आत्मनि तुष्यति सुखमात्यन्तिकं यत्तत् करेक्ट बहिनी करेक्ट सुखमात्यन्तिकं यत्तत् बुद्धिग्राह्यमतीन्द्रियं वेति यत्र न चैवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा चापरं लाभं मन्यते नात्तिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्या दुःखसंयोगवियोगं योगसंज्ञितम् निश्चयेन सनिश्चयेन येन योक्तव्यः योगो निर्विण्णचेतसा संकल्पप्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनस्सैवेन्द्रियग्रामं विनियम्य समन्ततः शनैरुपरमेत् बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियम्य तत् आत्मन्येव वशं नयेत् प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषम् युञ्जन्नेवं सदात्मानं यो हि विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् सुखे अत्यन्तं सुखमश्नुते सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते
सर्वभूतस्ततात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां एकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच यो यो यै यो यै योगं यो यै योगं त्वया प्रोक्तः रैट भगिनी यो यै योगं योऽयं योगस्त्वया योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि संचलत्वात् स्थितिं स्थिरां चञ्चलं हि मनः कृष्ण प्रमाधि बलवत्दृढं तस्याहं निग्रहं मन्ये वायोरिव स दुष्करम् श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गृह्यते असंयतात्मनात्मानः योगः असंयतात्मना योगः दुष्प्राप इति मे मतिः वश्यात् मनस्तु यतता शक्यो वाप्तुमुपायतः अर्जुन उवाच अयतिश्रद्धयोपेतः योगाचलितमानसः योगाचलितमानसः अप्राप्य योगसंसिद्धिं काङ्गतिं कृष्ण गच्छति कच्चिन्नो भयविभ्रष्टः छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणपति एतन्मे संशयं कृष्ण चेतुमर्हस्य शेषतः त्वदन्यः संशयस्यास्य चेता न ह्युपपद्यते श्रीभगवानुवाच पार्थ नैवेह नामुत्र
यत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं दुर्गतिं प्राप्त दुर्गतिं दुर्गतिं तात गच्छति प्राप्त पुण्य सुबाल लोकान् प्राप्य प्राप्य पुण्य शुभाल लोकान् कृतां लोकान् कृतां प्राप्त पुण्यकृतां लोकान् उषित्वा शाश्वती समाः शुचीनां श्रीमतां गेहे योगो भ्रष्टोऽभिजायते अथवा योगिनामेव कुले भवति धीमता एतत्ति दुर्लभतरम् लोके जन्म यदीदृशं लोके जन्म यदीदृशम् तत्र तं बुद्धियो संयोगम् योगात् तत्र तं बुद्धि संयोगम् तं लभते पौर्वदेहिकम् यतते च ततो भूयः संसिद्धिं कुरु नन्दन संसिद्धौ कुरु नन्दन पूर्वाभ्यासेन तेनैव योगी ह्रियते पूर्वाभ्यासेन ये तेनैव क्रियते ह्यवशोऽपि सः जिह्वासुरपि योगस्य जिह्वासुरपि योगस्य संसिद्धौ कुरु नन्दनो भगिनि ब्रह्मादिवर्तते रिपीट दिस श्लोक भगिनि पूर्वाभ्यासेन तेनैव ह्रियते ह्यवशोऽपि सः जिह्वासुरपि योगस्य सप्तब्रह्मादिवर्तते प्रयत्नात्यतमानस्तु संसिद्ध योगी संशुद्ध मानसः किल्बिषः योगी संशुद्ध किल्पिषः अनेक जन्म संसिद्धौ
अनेकजन्म संसिद्धौ ततो याति याति परां गतिम् प्रयत्नात्यतस्तु then योगिन् यो अतिको next तपस् next तपस्विभ्यो तपस्विभ्योऽधिको योगी तपस्विभ्योऽधिको योगी ज्ञान ज्ञान ज्ञानभ्योऽपि correct ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी योगी भवार्जुन तस्मात् योगी भवार्जुन योगी सदा योगिनामपि योगिनां योगिनामपि सर्वेषां योगिनामपि सर्वेषां आत्मना श्रद्धावान् भजते यो माम् स योगी समे युक्त समे तमो मतः समे युक्त तमो मतः yes ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः क्षयिष्यामि मा शुचः. So very many. good congratulations Bani, you completed 6th chapter with lot takes no bagni. A few places just 1 or 2 letters missed. Maybe you can correct it in next session. The last 7 slokas not by heart. Today only I by memorized. Okay. Okay, only you only corrected anuswaras and few places only little bit 1 or 2 letters here and there it's gone. Jignasurapi. Jignasurapi. Is there in between. Jignasurapi. Jignasurapi. I will practice. Okay. Dhanyawad Bani. Shall I stop the yes.